हरिः ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। बृहद्वामरुतः वृष्णिमातरः सुभुञ्जावानो विदधे कुजमयः अग्निजिह्वामणवः शूरचक्षसो विश्वे नो देवाः अवसागमन्यः भद्रं कर्णेभिः देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवागुंसस्तनूभिर्वसीमहि देवहितं यदायुः। सतमिन्नु शरदो अन्ति देवा यत्रान् शक्राजरसंधनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारिरीखतार्युर्गन्तो अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं गुरु सन्नः गुरुर्यजाभ्यो भयं नः पशुभ्यः विस्मानि देव सवितुर्दूरितानि परासुवः यद्भद्रा तन्नया सुवः। आरंभे कर्मणि विघ्नास्तु। स्वस्ति श्रीमन्महागणाधिपतये नमो नमः। हाथ में से पुष्प लेना है और दो दो पुष्प की पंखुड़ियां गणेश जी के चरणों में छोड़ते हुए बाएं हाथ लेफ्ट में लीजिए, लेफ्ट हाथ दो दो पंखुड़ियां छोड़ते हुए गणेश जी के चरणों में सभी को नमस्कार करना है। उनके अंदर ही पर ब्रह्म स्वरूप गणपति महागणपति के चरणों में छोड़ते हुए सभी देवी देवताओं का स्मरण करना है, प्रणाम करना है। हरि ओम स्वस्ति श्रीमन्महागणाधिपतये नमः। श्री लक्ष्मी नारायणाभ्यां नमः। श्री उमा महेश्वराभ्यां नमः। श्री वाणी हिरण्यगर्भाभ्यां नमः। श्री सच्चिपुरंदराद्याभ्यां नमः। श्री इष्ट देवताभ्यो नमः। श्री कुलदेवताभ्यो नमः। श्री ग्राम देवताभ्यो नमः। श्री स्थान देवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो दिव्यै नमः। सर्वाणि तीर्थाय नमः। सर्वेभ्यो तीर्थेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो आचार्येभ्यो नमः। एतत् कर्म प्रधान श्री सत्यनारायण देवताभ्यो नमो नमः।